सततं विश्वक्षेणं तमाश्रये व्यासं वसिष्ठनप्तारां सिक्तै पौत्रमकल्मषं पराशरात्मजं वन्दे सुखदातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे येष स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे हरे कृष्ण। चरणमत् श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तानवं पुनरेवाभ्यभाषत। ఎవరు చదివే వాళ్ళు లేరా మాతాజీ? యుధిష్ఠిర ఉవాచ హరే అలా కృష్ణ. కాదు చదివేది, కొద్దిగా ఏదో మరీను కాకుండా కొద్దిగా చదవండి. ఏమంటారు, ఒక 4-5 శ్లోకాలు అట్లా, ఏదో ఆ ఒకటి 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 అట్లా కాదు, అది డిస్టర్బ్ గా ఉంటుంది. ఇప్పుడు ఎట్లయితే మనం చదువుతున్నాం. మాతాజీ మీరు ఫోన్ కదలకుండా పెట్టండి, లేదు అంటే వీడియో ఆఫ్ చేయండి. మీరు దాన్ని అటు ఇటు తీసుకుంటే చూసే వాళ్ళ కళ్ళు బెదురుతాయి అనమాట. అది ఫోన్ కదలకుండా పెట్టాలి. ఫస్ట్ ఉన్న ధ్యానం మొత్తం నేనే చదువుతాను ప్రభుజీ, మళ్ళీ తర్వాత ఒక్కొక్కరు ఒక శ్లోకం చదువుతాం. అదే చెప్పేది నేను, కొద్దిగా మీకు ఇప్పుడు ఏ విధంగా అయితే మనం చదువుతున్నామో అలా. సర్వాణి భూతాని భవంత్యాదియుగాగమే యస్మిన్ చ ప్రళయం యాంతి పునరేవ యుగక్షయే తస్య లోకా ప్రధానస్య జగన్నాథస్య భూపతే విష్ణుర్నామ సహస్రం మే శృణు పాపభయాపహం యాని నామాని గౌణాని విఖ్యాతాని మహాత్మనః ఋషిభిః పరిగీతాని తాని వక్ష్యామి భూతయే ఋషిర్నామ్నాం సహస్రస్య వేదవ్యాసో మహామునిః ఛందోనుష్టుప్తదా దేవో భగవాన్ దేవకీ సుతః అమృతాంశోద్భవో బీజం శక్తిర్దేవకీ నందనః త్రిసామాహృదయం తస్య శాంతర్జే వినియుజ్యతే విష్ణుం జిష్ణుం మహావిష్ణుం ప్రభవిష్ణుం మహేశ్వరం అనేకరూప దైత్యాంతం నమామి పురుషోత్తమం అస్య శ్రీ విష్ణు సహస్రనామ స్తోత్ర మహామంత్రస్య శ్రీ వేదవ్యాసో భగవాన్ ఋషిః अनुष्टुप् छन्दः श्री महाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरीति बीजं देवकी नन्दनः षष्ठेति शक्तिः उद्भवः क्षोभनो देव इति परमो मन्त्रः शङ्कर्भृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वाघ्राधरैस्तध्यं रथाङ्गपाणिरक्षोभ्यैति नेत्रं त्रिसामः सामगत् सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामे जपे विनियोगः। ध्यानं क्षीरोदण्डप्रदेशे शुचिमनिविलसैकते मौक्तिकानां माला क्लुप्लासनस्तस्फटिकमणिनिभैर्मौक्तिकर्मैण्डिताङ्गः शुभ्रैरभ्रैरदभ्रै परिविरचितैर्मुक्तपीयूषवर्षैः आनन्दिनः पुनीयातरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वयदुसुरनिलः चन्द्रसूर्यौ च नेत्रे कार्णावासा शिरो धर्मकमभिदहनो यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वं सुरनरकगको भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगमं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवस्ताङ्गं कौस्तुभोस्थिताङ्गं
पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। छायायं पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदास्यामं हायतं क्षमलङ्कृतं चन्द्राननं चतुर्बाहं श्रीवस्ताहि सवचक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। हरिः ओम्। చదవండి మాతాజీ. हरिः ओम्। ॐ विष्णुं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः स्थाणुः भूतादिर्नदिरव्ययः समुद्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनस्वष्टा स्तविष्टः स्थविरो ध्रुवः आग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतश्रिककुब्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दूरादर्शः कृतघ्नः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजापवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः अमृतशाश्वतः सानुः वरारोहो महात्तपाः। हरे చదవండి. हरे कृष्ण। सर्वग सर्व विद्वान्हो विश्वकेन्सो जनार्दनः वेद भेद विद्यव्यंगो वेदांगो वेद वित्पकिः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्भुः चतुरंष्ट चतुर्भुजः भ्राजिष्ठुर्भोजन भोक्ता सहिष्ठुर्भगदादिचः अनोगो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघ शुचिरुजितः अतीन्द्र संग्रह सर्गो धृतात्मनियो योमः वेद्यो वैद्यः सदा योगी वीराः माधवो मधुः अतीन्द्रयोः महामायो महात्पासोय महाबलः महाबुद्धिर्मिरवीर्यो महाशक्तिर्मरद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिधृत् महेश्वासो महीभर्ता श्रीनिवास सत्सांगतिः अनिरुद्ध सुरांगदो गोविंदो गोविंदापतिः मरचिर्दमनोहंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतापः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सदा सन्दात सन्धिमान् स्थिरः अजो दुर्मर्शन शास्ता विस्तृतात्मसुरारिः गुरुर्गुतमो दाम सत्य सत्य पराक्रमः निमिषो निमिषस्वग्गी वाचस्पतिरुदारतिः अग्रनिर्गामानि श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्त संप्रमर्दनः असंहवृत्तको वह्निः अनोलोचन धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वसुग्रीश्वर विभुः सत्कर्ता सत्कर्ता साधुः जुहुर्नारायणो नरः असंख्यो यो प्रमेयात्मा विशिष्ट शिष्टत कृच्युचिः सिद्धार्थः सिद्ध संकल्पः सिद्धितः सिद्ध साधनः वृषा हि वृषहो विष्णु वृषपर्व वृषोदरः
वर्तनो वर्धमानश्च विविकत्त स्तुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो ब्रह्मद्रूपः शिविष्टः प्रकाशनः ओजस्तेजो द्युत्युद्धरः प्रकाशात्मा प्रजा प्रतापनः बुद्धः सृष्टाक्षरो मन्त्रः चन्द्रांशुष्पार्भास्कर्यद्युतिः अमृतांशाद्भुवो भानुः शशिबिन्दुः सुश्वेश्वरः औषधं जगत्ते सेतुः सत्यधर्म पराक्रमः भूतभव्य भवन्नादः पवनः पावनो नलः काम काम कामः कामत्कुत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावन्तो नैकामयो महाशनः अदृश्यो व्यक्तरूपच्च सहस्रजित् दनन्तजित् इष्टविशिष्टो शिष्टेष्टः शिखन्नी नहुषो वृषः क्रोधोः क्रोधकृत्कार्त विश्वबाहुर्मदीरः अच्युतः प्रदितः प्राणः प्रारदो वामनुजः अपां निधिः रधिष्ठानम् अप्रतमं प्रतिष्ठतः. हरे कृष्ण. మాతాజీ మీరు చదవండి. हरे कृष्ण. क्रोधो क्रोधकृत्तार्ता विश्वबाहुर्महीधरः अच्युतः प्रदितः प्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठतः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवा पुरन्दरः अशोकस्तारणास्तारः सूरसौरीजनेश्वरः अनुकूला सुतावर्तः पद्मी पद्मानिवेक्षणः पद्मनाभो रवीन्द्राक्षः पद्मगर्भः शरीरभृत् महर्षि बुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्ष्मणो लक्ष्मीवान् समतिज्ञायाम् विक्षरो रोहितो मार्गो हेतुर्दामोदर सहः महीधरो महाभागो वेगन् वानामिताशनः उद्भवः क्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्तिः परमस्पृष्टः तुष्णः पुष्टसुभोक्षणः रामो विरामो विरजो मार्गो नेय नयो नयः विरशक्ति मतां श्रेष्ठो धर्मो धर्म विदित्तमः वैकुण्ठ पुरुषः प्राणः प्राणदः प्रणवः मृदुः हिरण्यगर्भः श्रुतघ्नो वाप्तो वायुधरदोक्षजः ऋतुस्सु दर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् आरो अर्धो महाकोशो महाभागो महाभोगो महाधनः अन्विन्यास्तविष्णो भूः धर्मयूपो महामकः नक्षत्रनेमि नक्षत्रीक्षमं क्षामस्य मीहनः यज्ञयुज्यो महेज्यश्च ऋतुस्वक्षत्रं सताङ्गतिः सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतस्सु मुखाश्मुक्षः सुघोषस्सु कदस्सुहृत् मनोहरो जितकृदो वीरबाहुर्वीराधारणः स्वापनः स्वसो व्यापी नैकात्मा नैकर्मकृत् वत्सरो वत्सलो पत्नी रत्नगर्भोदनेश्वरः धर्मगुर्भर्मकुर्धर्नि सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभस्तिनेमि तत्रस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गस्ताज्ञानागम्यः पुरातनः शरीराभूता वृद्धोक्ता कम्पीन्द्रो भूरिरक्षणः सोमपहो मृत तपस्सोमः पुरिजित् पुरुषोत्तमः विनयोजा వేరే వాళ్ళు చెప్తారేమో మాతాజీ. హరే కృష్ణ. మీ చదువు మాతాజీ. హరే కృష్ణ. सोमापोमृतपः सोमः पुरुजित् पुरुषोत्तमः विनयोजयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितमिक्रमः अम्भो निधिरनन्तात्मा महोदधिशयान्तकः अजो महर्ष स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः महर्षि कपिलाचार्यः कृतघ्नो मेदिनीपतिः
त्रिपदस्सी दशादक्षो महाशृङ्खकृतान्तकृत् महावराहो गोविन्दः शुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदस्वाङ्गोजितकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगाः नन्दीवनमालीहलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुद्धारुणो द्रविणप्रदः दिव्यसुक्सर्वदृग्ध्यासो वासस्पतिरयो निजः त्रिसामासामकः साम निर्वाणं भेषजं भिषक् सन्न्यासकृत्समः शान्तिर्निष्ठिः शान्तिपरायणम् शुभांगः शान्तिदः षष्ठा कुमुदः कुवलेशयः गोहितो गोपदिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृतात्मा संक्षेप्ता क्षेमकुत्सिवः श्रीवस्तवक्षाः श्रीभासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः सतानन्दो नन्तिज्योतिर्घनेश्वरः विजिदात्मा सत्कीर्तिन संशयः उदीर्णः सर्वतक्षक्षुः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूति विशोकशोकनाशनः। हरे कृष्ण। अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः सौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशवपुर्विष्णुः वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्मा ब्रह्मविवर्तनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतवासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो दापराजितः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकः सवः कः किं यत्पदनमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदी वीरः विषमः शून्यो घृतासीरच्चलच्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोककृत् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वसहस्रभुताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विदेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहो सुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्तनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविद्य హరే కృష్ణ. ఎవరైనా ఉన్నారా? హరే కృష్ణ. సువర్ణ బిందో రక్షోప సర్వవాగీశ్వరేశ్వరః మహాప్రదో మహాగుర్తో మహాభూతో మహానిధిః కుముదః కుందరః కుందః పర్జన్యః పావనోనిలః అమృతాంశో మృత్యవనపుః సర్వజ్ఞ సర్వతోముఖః సులభ సువ్రతః శ్రితః శత్రుజిర్చతుర్వాతాపనః న్యగ్రోదో ముంబోరోశ్వతః చానురాంధ్రనిషూదనः సహస్రాక్షి సప్తజిహ్వా సప్తయుధాః సప్తవాహనः అమూర్తిరనగోచింతో భయకృదయానాశనः అనుర్భిహృతస్య స్థూలో గుణ భృగున్నోర్గో మహాన్
अधृत स्वास्थः प्राङ्वर्षो वंशवर्धनः भारभृत् कथितो योगि योगी च सर्वकापदः अस्त्रमस्त्रमः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दयीयतदमः अपराजितस्वर्वो सहो नियन्ता नियमोऽयमः सत्त्वव्यान् सात्विक स्वस्त्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्ः प्रियकृत् प्रीतिवर्धनः विहाय सगतिरोर्जति सुरुचितुर्हत्र भुग्विभुः रविर्विलोचन सूर्यः सविता रविलोचनः अनन्तो हृत भुग्भोक्ता सुखतो नैकदोग्रजः अनिर्विन्न सदा मर्षि लोकाधिष्ठानमद्भुतः सनात सत्सानमनतमः कपिलः कपिर्ययः स्वस्ति स्वस्तिकृत स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रमूर्जित शासनः शब्दातिक शब्दस्सः शिशिरश्वरीकरः अक्रूरः पेशरो दक्षो दक्षिणः क्षमिनां वरः विद्वत्तमो भीतभयः पुण्यश्रवण कीर्तनः उत्तरानो दृष्टुत्तिः पुण्यो दुःस्वप्ननाशनः वीराः रक्षणस्तन्तो जीवनं परव्यस्थितः अनन्तरूपोऽनन्तः जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भो लक्ष्मीः सुवीरो रुचिताङ्गदः जननो जन्म जन्मादि भीमो भीम पराक्रमः आधारनिलयो दाता पुष्पहासक प्रजागरः ऊर्ध्वगस्वत्तदाचरः प्राणदः प्रणव प्रणः प्रमाणं प्राणनिलयं प्राणकृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्म जन्म मृत्युजरागतिगः भूर्भुवस्व स्वस्तरुस्तागरः सविता प्रपितामहः यज्ञो यज्ञपतिर्वग्न यज्ञगो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञभुक् यज्ञसाधनः यज्ञादकृत् यज्ञगुह्यम् अन्नमानद एव च आत्मयोनि संव्याजौतो वैकानः सामगामनः देवकीनन्दन स्रष्टाक्षिष्टिजः पापनाशनः शङ्खभृत् नन्दकी शक्री शारज्गदान्वगदाधरः रतङ्गपाणि रक्षोभ सर्वप्रहारणायुधः षड्जभृत् नन्दकी चक्र शारज्गदन्वा गदाधरः रतङ्गपाणि रक्षोभ सर्व श्रीपरणायुधः वनमाली गच्छाराज्ग शङ्खचक्री की नन्दकी श्रीमन्नारायणो विष्णु वासुदेवो विरक्षतु वनमाली गदी शाराज्गी शङ्खचक्री की नन्दकी श्रीमन्नारायणो विष्णु वासुदेवो विरक्षतु శ్రీ విష్ణు సహస్రనామం సూత్రం సంపూర్ణం. హరే కృష్ణ. మాతాజీ మీరేమైనా పారమాట ఉంటే చెప్పండి. హరే కృష్ణ. మాతాజీ ఇంకా ఉంది కదా మాతాజీ, గౌరీ మాతాజీ. ఉత్తర పీఠిక. హరే కృష్ణ. చదవండి. उत्तर पीठिका ईदीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं इदं शृणुयात् नित्यं यच्छापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः वेदाङ्गतो ब्राह्मणश्च क्षत्रियो विग्रहे भवेत् वैशोधनसमृद्धश्च शूद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी च तवाप्नुयात् कामानवाप्नुयात् कामी प्रजाति चाप्नुयात् प्रजां भक्तिमान्यः सदत्थाय शुचिस्तत्कतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च चलां श्रियमाप्नोति श्रेयं प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवच्च रोगो दुचिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बन्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन् आपदः दुर्गान्यातित्रत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मध्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानाम् अशुभं विद्वते क्वचित् जन्ममृत्युजराव्याधिभयं नैवोपजायते इमं स्तवमधीयानश्रद्धा भक्तिसमन्वितः युज्येतात्मसुखशान्तिश्रीगुतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न सुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौ हि सचन्दात्कनक्षत्रकं दिशो भूर्महादधिः वासुदेवस्य वीर्येण विद्रुतानि महात्मनः सस्रासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वसे वर्तते
तः कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वगमनामाचार्य प्रथमं परिकल्पितः। हरे कृष्ण। हरे कृष्ण। हरे कृष्ण। आचार्य प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि दातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तदा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेत्सर्वं जनार्दनात् एको विष्णुर्महाद्भूतं भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्म भुङ्क्ते विश्वभुग्वयः इमं स्तवं भगवतो विष्णुर्वासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्षा पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां त्राता भवजनार्दन। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः ॐ नमः इति व्यास उवाच वासानावाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ॐ नमः इति पार्वत्युवाच केनोपायेन लघुना विष्णुर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने रामनाम वरानन ओं नमः इति। చదవండి మాతాజీ. లక్ష్మి सहस्रकोटियुगधारिणे नमः। ब्रह्म संजय उवाच उवाच यत्र योगीश्वरः। ब्रह्म उवाच हरे कृष्ण। नमोस्तनन्ताय सहस्रमूर्तये చదవండి. ब्रह्मोवाच नमोस्तन्यान्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहने सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सहस्रकोटियुगधारिणे ओं नमः इति संजय उवाच यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्री विजयो भूतिः ध्रुवानीतिः मतिर्मम। श्रीभगवानुवाच अनन्ताश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय चतुष्कृतं धर्म संस्थापनार्थाय संभवामि युगे आत्माविषन्नासिद्धाच्च घोरेषु च वादिषु वर्तमानाः सङ्कीर्तनारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति। कायेन वाचा मनसेन्द्रियर्वा बुद्धात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणेति समर्पयामि। इति श्रीमहाभारते शतसहस्रिकायां संहितायां वैशाखिकायाम् अनुनासिकपर्वणि श्रीभीष्मयुधिष्ठिरसंवादे श्रीविष्णुसहस्रनामस्तोत्रं सम्पूर्णम्। श्रीकृष्ण।